भविष्यपुराणम् उत्तरपर्व 40+100तमोऽध्यायः। दीपालिकोत्सववर्णनम्। श्रीकृष्ण उवाच पुरा वामनरूपेण याचयित्वा धरामिमां बलियज्ञे हरिः सर्वं क्रान्तवान् विक्रमैस्त्रिभिः। इन्द्राय दत्तवान् राज्यं बलिं पातालवासिनं कृत्वा दैत्यपतेर्वासम् अहोरात्रं पुनर्नृप। एकमेव हि भोगार्थं बले राज्येति चिह्नितं स रहस्यं तदेतत्ते कथयामि नरोत्तम। कार्तिके कृष्णपक्षस्य पञ्चदश्यां निशागमे यथेष्टचेष्टदैत्यानां राज्यं तेषां महीतले। युधिष्ठिर उवाच निःशेषेण हृषीकेश कौमुदीं ब्रूहि मे प्रभो किमर्थं दीयते दानं तस्यां का देवता भवेत्। किं स्त्वितस्यै भवेद्देयं केभ्यो देवं जनार्दन प्रहर्षकोऽत्र निर्दिष्टः क्रीडा कात्र प्रकीर्तिता। श्रीकृष्ण उवाच कार्तिके कृष्णपक्षे च चतुर्दश्यां दिनोदये अवश्यमेव कर्तव्यं स्नानं नरकभीरुभिः। अपामार्गपल्लवान् वा भ्राभयेन्मस्तकोपरि शीतालोष्टसमयुक्तसङ्कटकदलान्वितान् हरपापमपामार्गभ्राम्यमाणं पुनः पुनः आपदं किल्बिषं चापि ममापहार सर्वशः। अपामार्ग नमस्तेस्तु शरीरं मम शोधय इत्यपामार्गभ्रमणमन्त्रः। ततश्च तर्पणं कार्यं धर्मराजस्य नामभिः। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च नरकाय प्रदातव्यो दीपः सम्पूज्य देवताः। ततः प्रदोषसमये दीपान् दद्यान्मनोरमान् ब्रह्म विष्णु शिवादीनां भवनेषु मठेषु च कोट्टागारेषु चैत्येषु सभासु च नदीषु च प्रकारोद्यानवापीषु प्रतोलीनेष्कुटेषु च सिद्धार्हबुद्ध चामुण्डा भैरवायतनेषु च मंदरासु विविक्तासु मंदुरासु विविक्तासु हस्तिशालासु चैव हि। एवं प्रभातसमये मावास्यायां नराधिप स्नात्वा देवान् पितॄन् भक्त्या सम्पूज्याथ प्रणम्य च कृत्वा तो पार्वणं श्राद्धं दधिक्षीरघृतादिभिः भोज्यैर्नानाविधैर्विप्रान् भुजयित्वा क्षमाप्य च। ततोपराह्नसमये घोषये नगरे नृपः अद्य राज्यं बलेर्लोका यथेष्टं मोद्यतामिति। लोकश्चापि परे हृष्ये सुधाधवलिताजिरे वृक्षचन्दनमालाढ्यैश्चर्चिते च गृहे गृहे द्योतपानरतोद्रुप्त
नरनारी मनोहरे नृत्यवादित्रसङ्घुष्टे सम्प्रज्वलितदीपके अन्योन्यप्रीतिसंहृष्टदत्तलाभेन वैजने ताम्बूलहृष्टवदने कुङ्कुमक्षोदचर्चिते दुक्कोलपट्टने पत्ये स्वर्णमाणिक्यभूषिते अद्भुतोद्भट शृङ्गार प्रदर्शित कुतूहले युवती जनसङ्कीर्ण वस्त्रोज्ज्वल विहारिणी दीपमाला कुले रम्ये विध्वस्तध्वान्तसञ्चये प्रदोषे दोषरहिते शस्तदोषागमे शुभे शशिपूर्णमुखाभिश्च कन्याभिः क्षिप्ततण्डुलं नीराजनं प्रकर्तव्यं वृक्षशाखासु दीपकैः भ्राम्यमाणो नतो मूर्ध्नि मनुजानां जनाधिपः वृक्षशाखान्तदीपानां निरस्ताद्दर्शनाद्व्रजेत् नीराजनं तु तेनेह प्रोच्यते विजयप्रदम् तस्माज्जनेन कर्तव्यं रक्षोद्दोषभयापहम् यात्राविहारसञ्चारे जय जीवेति वादिनां क्षुद्रोपसर्गरहिते राजचौरभयोज्जीर्ते मित्रस्वजनसम्बन्धे सुहृत्प्रेमानुरञ्जिते ततोऽर्धरात्रसमये स्वयं राजा व्रजेत्पुरम् अवलोकयितुं रम्यं पद्भ्यामेव शनैः शनैः महता तूर्यघोषेण ज्वलद्भिर्हस्तदीपकैः कृतशोभां पुरीं पश्येत् कृतरक्षां स्वकैर्नरैः तं दृष्ट्वा महदाश्चर्यं वृद्धिं चैवात्मनः शुभाम् बलिराज्यप्रमोदं च ततः स्वगृहमाव्रजेत् एवं गते निशार्धे तु जने निद्रार्द्रलोचने तावन्नगरनारीभिः शूर्पडिण्डिमवादनैः निष्क्राम्यते प्रहृष्टाभे लक्ष्मी स्वगृहाङ्गणात् ततः प्रबुद्धे सकले जने जातमहोत्सवे माल्यदीपकहस्ते च स्नेहनिर्भरलोचने वेश्यविलासिनी सार्धं स्वस्वस्तिमङ्गलकारिणी गृहात् गृहं व्रजन्ती च पादाभ्यङ्गप्रदायिनी पिष्टकोद्वर्तनपरे गुरुशुश्रूषणाकुले द्विजाभिवादनपरे सुखराज्याभिवीक्षणे सुवासिनीभ्यो दाने च दीयमाने यदृच्छया यथा प्रभातसमये राजार्हमाणयेज्जनम् सद्भावेनैव सन्तोष्य देवा सत्पुरुषाद्विजाः इतरे चान्नपानेन वाक्प्रदानेन पण्डिताः वस्त्रैस्ताम्बूलदानैश्च पुष्पकर्पूरकुङ्कुमैः भक्ष्यैरुच्चवचैर्भोज्यैरन्तःपुरविलासिनीः ग्रामैर्विषयदानैश्च सामन्तनृपतीन्धनैः पदातीन् अङ्गसंलग्नान् ग्रैवेयकटकैस्वकान् स्वयं राजा तोषयेत् स जनान् भृत्यान् पृथक् पृथक्
यथार्हं तोषयित्वा ततो मल्लनटान् भटान् वृषभान् महिषांश्चैव युध्यमानान् परैः सह गजानश्वांश्च योधांश्च पदातीन् समलङ्कृतान् मञ्चारूढ स्वयं पश्येन् नटनर्तकचारणान् क्रुद्धपये दानये च गोमहेश्यादिकं ततः दिष्ट्या कार्यं पयोज्योतिरुक्तिप्रत्युक्तिकावदेत् ततः पराह्नसमये पूर्वस्यां दिशि भारत मार्गपालें प्रबध्नीयात् तुङ्गस्तम्भेऽथ पादपे कुशकाशमयीं दिव्यां सम्भवे बहुभिर्वृताम् पूजयित्वा गजान्वाजीन् सार्धेयामत्र ये गते गावो वृषा समहिषा मण्डिता घटिकोत्कटाः कृते होमे द्विजेन्द्रैस्तु गृह्णीयान् मार्गपालिकां राष्ट्रभोज्येन धाराभिः सहस्रेण शतेन वा स्वशक्त्यपेक्षया वापि गृह्णीयात् वामभोजनैः मातुकुलं पितृकुलम् आत्मानं सह बन्धुभिः सन्तारयेत् सकलं मार्गपालीं ददाति यः नीराजनं च तत्रैव कार्यं राज्ञे जयप्रदम् मार्गपालीतलेनेत्थं हयगावो गजावृषाः राजानो राजपुत्राश्च ब्राह्मणा शूद्रजातयः मार्गपालीं समुल्लङ्घ्य नीरुज स्यात् सुखी सदा कृत्वैतत्सर्वमेवेह रात्रौ दैत्यपतेर्बलेः पूजां कुर्यान् नरः साक्षात् भूमौ मण्डलके कृते बलिमालिक्य दैत्येन्द्रं वर्णकैः पञ्चरङ्गकैः सर्वाभरणसम्पूर्णं विद्यावल्या सहासितं सर्वाभरणसम्पूर्णं विन्ध्यावल्या सहासितं कूष्माण्डबाणजङ्घोरो मुरदानवसंवृतं सम्पूर्णहृष्टवदनं किरीटोत्कटकुण्डलं द्विभुजं दैत्यराजानं कारयित्वा नृपस्वयं गृहस्य मध्ये शालायां विशालायां ततोर्चयेत् भ्रातृमन्त्रिजनैः सार्धं सन्तुष्टो वन्दिभिस्तुतः कमलैः कुमुदैः पुष्पैः कह्लारैः रक्तकोत्पलैः गन्धधूपान्ननैवेद्यैरक्षतैर्गुडपूपकैः मध्ये मांससुरालेह्ये दीपवर्त्युपहारकैः मन्त्रेणानेन राजेन्द्र समन्त्री स पुरोहितः बलिराजनस्तुभ्यं विरोचन सुतप्रभो भविष्येन्द्र सुराराते पूजेयं प्रतिगृह्यताम् एवं पूजां नृपकृत्वा रात्रौ जागरणं ततः कारयेत् प्रेक्षणीयादि नटक्षत्रकथानकैः लोकश्चापि गृहस्यान्ते शय्यायां शुक्लतण्डुलैः संस्थाप्य बलिराजानं फलैः पुष्पैश्च पूजयेत् बलिमुद्दिश्य दीयन्ते दानानि कुरो नन्दन यानि तान्यक्षयान्योर्मयैवं सम्प्रदर्शितम् यदस्यां दीयते दानं स्वल्पं वा यदि वा बहु
तदक्षयं भवेत् सर्वं वैष्णवप्रीतिकरं परम्। विष्णुना वसुधा लब्धा प्रीतेन बलये पुनः उपकारः करो दत्तश्चासुराणां महोत्सवः। ततः प्रभृते राजेन्द्र प्रवृत्त कौमुदी पुनः सर्वोपद्रव विद्रावी सर्वविघ्नविनाशिनी। लोकशोकहरिकाम्य धनपुष्टि सुखवः कुशब्देन महीज्ञेय मुदिहर्षे ततः परम्। धातुज्ञैर्नैगमज्ञैश्च तेनैषा कौमुदी स्मृता कौमोदन्ते जना यस्यां नानाभावैः परस्परा। हृष्टस्तुष्ट सुखायत्तास्तेनैषा कौमुदी स्मृता कौमोदानि बलैर्यस्माद् दीयन्ते स्यां युधिष्ठिर। अर्थार्थे पार्थभूमौ च तेनैषा कौमुदी स्मृता एकमेव महोरात्रं वर्षे वर्षे विशाम्पते। दत्तं दानवराजस्य आदर्शमिव भूतले यः करोति नृपराष्ट्रं तस्य व्याधिभयं कुतः। कुत इति भयं तत्र नास्ति मृत्युकृतं भयं सुभिक्षं क्षेममारोग्यं सर्वसम्पद उत्तमाः। नीरुजश्च जनाः सर्वे सर्वोपद्रववर्जिताः कौमुदीकरणाद् राजन् भवतीह महीतले। यो यादृशेन भावेन तिष्ठत्यस्यां युधिष्ठिर हर्षदैन्यादिरूपेण तस्य वर्षं प्रयाति। रुदिते रोदिति वर्षं हृष्टो वर्षं प्रहृष्यति। भुक्तो भोक्ता भवेद्वर्षं स्वस्थ स्वस्थो भवेदिति। तस्मात् प्रहृष्टैस्तैस्तुष्टैश्च कर्तव्या कौमुदी नरैः। तस्मात् प्रहृष्टस्तैस्तुष्टैश्च कर्तव्या कौमुदी नरैः। वैष्णवी दानवी चेयं स्थितिपैत्री युधिष्ठिर। उपशमितमेघनादं प्रज्वलितदशाननं रमितरामं रामायणमिव सुभगं दीपदिनं हरतु वो दुरितम्। कौष्माण्डादानरम्यं कुवलयखण्डैश्च धातुकाभद्रम् शरदिव हरिगतनिद्रं दीपदिनं हरतु वो दुरितम्। दीपोत्सवे जनितसर्वजनप्रमोदां कुर्वन्ति ये सुमनसो बलिराजपूजां। दानोपभोगसुखवृद्धे शताकुलानां हर्षेण वर्षमिह पार्थिव याति तेषाम्। हर्षेण वर्षमिह पार्थिव याति तेषाम्। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे दीपालिकोत्सववर्णनं नाम 40 उत्तरशततमोऽध्यायः।